नमस्कारः। दशमीकक्षायाः मणिका-संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं द्वितीयाभ्यासस्य प्रथमं भागं पठामः। अस्मिन् अभ्यासे अव्ययपदानि इति विषयं पठामः। अधुना वयम् अधोलिखितं सम्भाषणं शृणुमः। प्रातः उपवनं गत्वा बालाः परस्परम् आलपन्ति। एतत् उपवनम्। उपवनं परितः वृक्षाः शोभन्ते। पश्य, अत्र बालकाः पादकन्दुकेन क्रीडन्ति। आम्, तत्र एका कन्या अपि सखीभिः सह क्रीडति। अत्र केचन जनाः तु शनैः शनैः भ्रमन्ति, केचित् च शीघ्रं शीघ्रं चलन्ति। पश्य, एकतः मालाकारः खनित्रेण भूमिं खनति, बीजं च वपति। सर्वत्र केदारेषु अनेकवर्णानि पुष्पाणि विकसन्ति। पुष्पैः सह कण्टकानि अपि भवन्ति, तथापि तानि सदा प्रसन्नचित्तानि एव। वयमपि पुष्पाणि इव सदा प्रसन्नाः भवेम। उपरि लिखितेषु वाक्येषु भिन्नवर्णपदानि चित्वा मञ्जूषायां लिखत। अस्मिन् सम्भाषणे केचन शब्दाः भिन्नवर्णैः लिखिताः सन्ति। अधुना तान् शब्दान् चित्वा मञ्जूषायां लिखामः। अत्र भिन्नवर्णपदानि सन्ति। परितः, अत्र, तत्र, अपि, तु, शनैः शनैः, शीघ्रं शीघ्रं, एकतः, च, सर्वत्र, सह, तथापि, सदा, एव, इव इति। एतानि पदानि अव्ययानि इति कथ्यन्ते। अव्ययं नाम किम् इति अधुना पश्यामः। यस्मिन् पदे लिङ्गविभक्तिवचनकारणात् परिवर्तनं न भवति, यत्पदं सदा एकेन एव रूपेण तिष्ठति, तत् नाम अव्ययम्। पूर्वतनेषु पाठेषु अस्माभिः पठितं यत् शब्दानां रूपाणि त्रिषु लिङ्गेषु, त्रिषु वचनेषु, सप्तसु विभक्तिषु च भवन्ति इति। त्रिषु लिङ्गेषु यथा बालकः इति पुल्लिङ्गे, बालिका इति स्त्रीलिङ्गे, फलम् इति नपुंसकलिङ्गे च वर्तते। त्रिषु वचनेषु यथा पुल्लिङ्गबालकशब्दस्य प्रथमाविभक्तेः त्रिषु वचनेषु रूपाणि, बालकः इति एकवचने, बालकौ इति द्विवचने, बालकाः इति बहुवचने च वर्तते। स्त्रीलिङ्गबालिकाशब्दस्य प्रथमाविभक्तेः त्रिषु वचनेषु रूपाणि बालिका, बालिके, बालिकाः। नपुंसकलिङ्गशब्दस्य रूपाणि फलं, फले, फलानि। अधुना बालका इति शब्दस्य सप्तसु विभक्तिषु रूपाणि पश्यामः। बालकः, बालकौ, बालकाः इति प्रथमा विभक्तिः। बालकं, बालकौ, बालकान् इति द्वितीया विभक्तिः। बालकेन, बालकाभ्यां, बालकैः इति तृतीया विभक्तिः। बालकाय, बालकाभ्यां, बालकेभ्यः इति चतुर्थी विभक्तिः। बालकात्, बालकाभ्यां, बालकेभ्यः इति पञ्चमी विभक्तिः। बालकस्य, बालकयोः, बालकानाम् इति षष्ठी विभक्तिः। बालके, बालकयोः, बालकेषु इति
सप्तमी विभक्तिः। हे बालक, हे बालकौ, हे बालकाः इति सम्बोधनप्रथमा विभक्तिः। अत्र सप्तसु विभक्तिषु त्रिषु वचनेषु च रूपाणां भेदः दृश्यते, परन्तु अव्ययपदानां सप्तसु विभक्तिषु त्रिषु लिङ्गेषु च एकमेव रूपं भवति। अव्ययानि यथा अत्र, तत्र, कुत्र, कदा, अधुना, परितः इत्यादयः, एतेषां रूपेषु परिवर्तनं न भवति, अतः एतानि अव्ययानि इति उच्यन्ते। अतः एव एवं वदन्ति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम् इति। अर्थात् यत्पदं सर्वेषु लिङ्गेषु सर्वासु विभक्तिषु सर्वेषु वचनेषु च न परिवर्तते तत् अव्ययम् इति। संस्कृतभाषायाम् अव्ययानि बहूनि सन्ति। अत्र कतिपयानि अव्ययानि एव दर्शितानि। मञ्जूषातः उचित अव्ययपदानि चित्वा रिक्तस्थानानि पूरयत। अत्र एका मञ्जूषा वर्तते। अस्यां कतिचन अव्ययानि प्रदत्तानि सन्ति। एतानि अव्ययानि पदानि अनुच्छेदस्य रिक्तस्थानेषु पूरयामः। मञ्जूषायाम् एतानि पदानि सन्ति। नूनम्, उच्चैः, अद्य, बहिः, मा, उपरि, अधः, अपि, अतः, विना, इतस्ततः च सर्वत्र। अनुच्छेदः। वने पशुमहोत्सवः अस्ति। मञ्चस्य सिंहः विराजते। आकाशे मेघाः सन्ति। मेघान् दृष्ट्वा मयूराः वृक्षाणां नृत्यन्ति। पशवः भ्रमन्ति। सर्पः कोटरात् आगच्छति। सर्पात् भीताः पशवः कोलाहलं कुर्वन्ति। कोलाहलं श्रुत्वा सिंहः गर्जति, आदिशति च। भोः, कोलाहलं कुरुत, शृणुत, अस्माकं जीवनं वृक्षान् असम्भवम्। वृक्षाः फलानि, छायां सर्वत्र दत्त्वा अस्मान् उपकुर्वन्ति। अस्माभिः वने वृक्षाः रक्षणीयाः। प्रथमरिक्तस्थानं वर्तते वने पशुमहोत्सवः अस्ति इति। अस्मिन् रिक्तस्थाने कश्चन कालबोधकः शब्दः अपेक्षितः अस्ति। यतोहि कालः न उक्तः अस्ति यत् महोत्सवः कदा अस्ति इति। मञ्जूषायां कालबोधकः एकः एव शब्दः वर्तते, अद्य इति। अतः रिक्तस्थाने अद्य इति अव्ययं पूरयामः। अधुना वाक्यं भवति वने अद्य पशुमहोत्सवः अस्ति इति। द्वितीयरिक्तस्थानं वर्तते मञ्चस्य सिंहः विराजते इति। मञ्चस्य इति पदे षष्ठी विभक्तिः वर्तते। मञ्जूषायां विद्यमानेषु पदेषु केषाम् अव्ययपदानां योगे षष्ठी विभक्तिः भवति? उपरि इति अव्ययस्य योगे, अधः इति अव्ययस्य योगे च षष्ठी विभक्तिः भवति। सिंहः पशूनां राजा वर्तते। राजा सर्वदा मञ्चस्य उपरि तिष्ठति। अतः रिक्तस्थाने उपरि इति अव्ययं पूरयामः। अधुना वाक्यं भवति मञ्चस्य उपरि
सिंहः विराजते इति। तृतीयं रिक्तस्थानं वर्तते आकाशे मेघाः सन्ति। अत्र किम् अव्ययं भवितुमर्हति? अत्र आकाशे सर्वत्र मेघाः सन्ति, आकाशे अपि मेघाः सन्ति इत्यपि भवति। आकाशे इतस्ततः मेघाः सन्ति इत्यपि भवति। आकाशे अद्य मेघाः सन्ति इत्यपि भवितुम् अर्हति। अतः सन्दर्भानुसारम् अव्ययानाम् उपयोगः करणीयः। अस्मिन् अनुच्छेदे तु सर्वत्र इति अव्ययम् सम्यक् अस्ति। अधुना वाक्यं भवति आकाशे सर्वत्र मेघाः सन्ति इति। चतुर्थं रिक्तस्थानं वर्तते मेघान् दृष्ट्वा मयूराः वृक्षाणां नृत्यन्ति। अस्मिन् वाक्ये रिक्तस्थानात् पूर्वं वृक्षाणाम् इति पदे षष्ठी विभक्तिः वर्तते। अतः मञ्जूषायां दत्तेषु अव्ययेषु उपरि अधः इति अव्ययद्वयमेव भवितुम् अर्हति। उपरि इति अव्ययस्य प्रयोगः पूर्वतनवाक्ये कृतमस्ति। अतः अस्मिन् वाक्ये अधः इति अव्ययमेव पूरणीयम्। अधुना वाक्यं भवति मेघान् दृष्ट्वा मयूराः वृक्षाणाम् अधः नृत्यन्ति इति। पञ्चमं रिक्तस्थानं वर्तते पशवः भ्रमन्ति इति। अस्मिन् रिक्तस्थाने किम् अव्ययम् उचितं भवति? अस्मिन् रिक्तस्थाने इतस्ततः इति अव्ययम् उचितम् अस्ति। अतः रिक्तस्थाने इतस्ततः इति अव्ययम् पूरयामः। अधुना वाक्यं भवति पशवः इतस्ततः भ्रमन्ति इति। षष्ठं रिक्तस्थानं वर्तते सर्पः कोटरात् आगच्छति। कोटरात् इति पदे का विभक्तिः वर्तते? कोटरात् इति पदे पञ्चमी विभक्तिः वर्तते। पञ्चमी विभक्तिः कस्य अव्ययस्य योगे भवति? पञ्चमी विभक्तिः बाहिः इति अव्ययस्य योगे भवति। अतः रिक्तस्थाने बहिः इति अव्ययम् पूरयामः। अधुना वाक्यं भवति सर्पः कोटरात् बहिः आगच्छति इति। सप्तमं रिक्तस्थानं वर्तते कोलाहलं श्रुत्वा सिंहः गर्जति इति। सिंहः सर्वदा उच्चैः गर्जनं करोति। अतः उच्चैः इति अव्ययम् रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति कोलाहलं श्रुत्वा सिंहः उच्चैः गर्जति इति। अष्टमं रिक्तस्थानं वर्तते कोलाहलं कुरुत। कुरुत इति क्रियापदं लोट्लकारे वर्तते। अतः मा इति अव्ययम् अत्र रिक्तस्थाने पूरयामः। अत्र विशेषः अस्ति लोट्लकारे निषेधार्थं मा इति अव्ययस्य प्रयोगः भवति इति। अधुना वाक्यं भवति कोलाहलं मा कुरुत इति। नवमं रिक्तस्थानं वर्तते अस्माकं जीवनं वृक्षान् असम्भवम् इति। अत्र वृक्षान् इति द्वितीया विभक्तिः वर्तते। विना इति अव्ययस्य योगे द्वितीया विभक्तिः भवति। अतः विना इति अव्ययम् रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति अस्माकं जीवनं वृक्षान् विना
असम्भवम् इति। दशमं रिक्तस्थानं वर्तते वृक्षाः फलानि छायां सर्वत्र दत्त्वा अस्मान् उपकुर्वन्ति इति। अस्मिन् रिक्तस्थाने मञ्जूषायां विद्यमानेषु अव्ययेषु किं भवति? अस्मिन् रिक्तस्थाने च इति अव्ययं भवति। अतः रिक्तस्थाने च इति अव्ययं पूरयामः। अधुना वाक्यं भवति वृक्षाः फलानि छायां च सर्वत्र दत्त्वा अस्मान् उपकुर्वन्ति इति। अस्मिन् रिक्तस्थाने अपि इति अव्ययस्य प्रयोगम् अपि कर्तुं शक्नुमः। यथा वृक्षाः फलानि छायाम् अपि सर्वत्र दत्त्वा अस्मान् उपकुर्वन्ति इति। 11 रिक्तस्थानं वर्तते अस्माभिः वने इति। अस्मिन् रिक्तस्थाने किम् अव्ययं सम्यक् भवति? अस्मिन् रिक्तस्थाने अतः इति अव्ययं सम्यक् भवति। अतः इति अव्ययस्य पूरणेन वाक्यं भवति अतः अस्माभिः वने इति। अस्मिन् रिक्तस्थाने नूनम् इत्यपि भवितुम् अर्हति। वाक्यं यथा नूनम् अस्माभिः वने इति। अन्तिमं रिक्तस्थानं वर्तते वृक्षाः रक्षणीयाः। अस्मिन् रिक्तस्थाने नूनम् इति अव्ययं पूरयामः। अधुना वाक्यं भवति नूनं वृक्षाः रक्षणीयाः इति। अस्मिन् वाक्ये एतानि अपि अव्ययानि भवितुम् अर्हन्ति। यथा अतः वृक्षाः रक्षणीयाः, अपि वृक्षाः रक्षणीयाः, सर्वत्र वृक्षाः रक्षणीयाः इति। अनेन सह द्वितीयाभ्यासस्य प्रथमः भागः समाप्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।